is Guntur, represented by Polishetty Shri Hari Prasad Rao, Polishetty Shyam Sundar. परमदयालो पाहि माम श्रृंगेरी जगद्गुरो पाहि माम भारती तीर्थ पाहि माम श्री गुरो पाहि माम परमदयालो पाहि माम श्रृंगेरी जगद्गुरो पाहि माम भारती तीर्थ पाहि माम श्री गुरो पाहि माम परम दयालो पाहि माम श्रृंगेरी जगद्गुरो पाहि माम भारती तीर्थ पाहि माम ओम हिरण्यवर्णाश्रुजद पावकायासुजाद कश्यपोऽयास्विन्द्र अग्निया गर्भं दधिरे विरोपास्थान आवश्यग्रस्यो नाभवन्तो व्यासादुं राजा वरुणो जातिमध्ये सत्यानृते अपपश्यन् जनानाम् अभस्तुतश्रुतजोजाः पावकास्थान आवश्यग्रस्यो नाभवन्तो व्यासान् देवादिविकृण्वन्ति भक्षैया अन्तरिक्षे बहुधा भवन्ति याः पृथिवीम् वजसोऽन्दन्ति शुक्रास्थान आवश्यग्रस्यो नाभवन्तो शिवेन वा चक्षुषा पश्यतापश्यपया धनवापस्पृषदत्वदम् मे सर्वागम् अग्निगम् रप्सुषतो हवे वोमजिवर्चोबलमोजो निधत्ता यजजः संव्रजदीरहावनदजाहते कस्माजानद्यो नामस्थजावो नामानि सिन्धवः यत्प्रेषिता वरुणेन दाश्यभगम् समवल्गदा तदा आत्मोदिन्द्रो वोजतेस्तस्मादापो अनुष्ठना अपकामग्रस्यन्दमाना अपि वरदवोहिकम् इन्द्रावशक्तविधर्देवीस्तस्माद्वारणामवोहितम् एको देवोपदच्छन्दमानागतावशम्
मन्येभ्य जानो अमृतस्य दधि हिरण्यवर्णा अद्रुपै गदावः आवोहिष्ठामयो भुवस्थान उद्देतधातना महेरनागदक्षते यो वश्यपदमोरदस्तस्य भादगते हनः उषदीर्वमारः तस्मारङ्गमामभोरस्य क्षयागजिन्वथा आवो जनगथाधनः दिविश्रयस्वान्तरिक्षेगतस्व पृथिव्यादम्भव ब्रह्मवत्तदमधि ब्रह्मवत्तदायत्वा आप्यारस्वतमेदुदे विश्वतस्वामवृष्णिनम् भवावादस्यदङ्गधे आप्यारस्वमलिन्दमदामविश्वाभिरोधिः भवानसप्पदस्तमः तन्देवनागुन्दमयन्द्वानासंवृष्टिनान्यभिमादिशाः आप्याजमानो अमृतानि स्वामदिविश्रभागस्युत्तमानधिष्व सद्योदातम् प्रपद्यामि सद्योदातार वै नमो नमः भवे भवे नाति भवे भवः समाम् भवोद्भवाय नमः वामदेवाद नमो ज्येष्ठाद नमः श्रेष्ठाद नमो रुद्राद नमः कालाद कलविकरणाद नमो बलविकरणाद नमो बलाद नमो बलप्रमथनाद नमः सर्वभूतदमनाद नमो मनोन्मनाद नमः अघोरेभ्योदघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वगर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवागधीमहि तन्नो रुद्रः कृतो ददात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु ददाधिवो शम्भवे नमः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवगुरो ऋषभे नमः नमस्ते अस्तु धन्वरे बाहुभ्यां ददे नमः ृषन्तहस्ते पिभर्षस्तवे शिवाङ्गिरित्वदाङ्कुरुमाहिगुंसेः पुरुषम् जगत् शिवेन अभ्यवोदधिवक्ता पदमोदयोऽभिषग अहेगत्तदर्वाञ्जम्भयन् सर्वासगाधान्यः असौ यस्ताम्रोऽर्णवभ्रस्य मङ्गलः ये देवागुम् रुद्राभितो दिक्षुश्रुतार्थः सर्वैमहे असौ योऽवसर्पदीरग्रीवो वियोगितः उदैनम् गोपा अदृशन् अदृशन्नुदहार्यः उदैनम् निश्च प्रमुञ्चधन्वस्तम्भनोरात्मनोर्जास्तदेहस्तगिनमपरादाभगवोपपादत्तनुस्तकुन्दहत्राक्षरेषुर्गशल्यानाम् मुखाधिवो नः सुमनाभव विद्यन्धनः कवर्दिनो विशल्यो बाणवागम् उदा अनेशन्नस्येतव आपुरस्य निषङ्गषिः याते हेतुर्मेधुष्टमहस्ते विभोपते धनुः प्रजास्मान् विश्वजस्तमरिक्ष्मजा परिभुजा नमस्ते अस्तानुधानानादृष्टवे उभाभ्यामदते नमो बाहुभ्यान्तवधन्वने परिदे धन्वनो हेतुरस्मान् विश्वतः अथोर इषुभिस्तवारे अस्मन्निधे हितम् नमस्ते अस्तु भगवन्विश्वेश्वरारमहादेवारत्रिमुरान्धकारत्रिकालाग्निकालाजकालाग्निरुद्रारहिलकण्ठारुतारसीमन्महादेवाय नमः नमो हिरण्यवाहवेदेनान्येभ्यः पुशोनाम् वदते नमो नमः स्वस्मिञ्जरारत्रीमदेवीनाम् वदते नमो नमो हरिकेशायोपवेदने पदरे नमो नमो हवस्य हेतेन गदाम् वदते नमो नमो रुद्रलयादने क्षेत्रा
सूताराणां पतने नमो नमः सूताराहन्दारमनानां पतने नमो नमो रोहिदारस्थपतने वृक्षाणां पतने नमो नमः मन्त्रणे वाणिदारे कक्षाणां पतने नमो नमः भवन्तने वाणिवसुदायौषधीनां पतने नमो नमः उच्चैर्घोदाराकृन्दगदेवतीनां पतने नमो नमः कृत्स्नवीदागधावते सत्तनां पतने नमः नमः सहमानादिनिव्याधिन आव्याधिनीनां पतने नमो नमः कृपभागनिषङ्गिणे निषङ्गिन इषुतिमते तस्कराणां पतने नमो नमो वञ्चते परिवञ्चते स्थानूनां असिमद्भोनक्तन्तरद्ध प्रगन्तानां पतने नमो नमः पतने नमो नम इषुमद्भोधन्वाभ्यष्टवो नमो नम आदन्वानेभ्यः प्रणुधानेभ्यष्टवो नमो नम छद्भोभ्यष्टवो नमो नम आसीनेभ्यश्वभ्यष्टवो नमो नम स्वभद्भो वो नमो नमस्तिष्ठद्भो धावद्भ्यष्टवो नमो नमः सभाभ्यः सभापतिभ्यष्टवो नमो नमो अश्वेभ्योऽश्वपतिभ्यष्टवो नमः नमः व्याधिनेभ्यो विविध्यन्देभ्यष्टवो नमो नम उगणाभ्यत्रुगम् भ्यष्टवो नमो नम गृच्छेभ्यो गृच्छपदिभ्यष्टवो नमो नमो व्रातेभ्यो व्रातपदिभ्यष्टवो नमो नमो गणेभ्यो गणपदिभ्यष्टवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यष्टवो नमो नम शल्लगेभ्यष्टवो नमो नमो रथेभ्यो रथेभ्यष्टवो नमो नमो रथेभ्यो रथपदिभ्यष्टवो नमो नमः सेनाभ्यसेनानिभ्यष्टवो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यष्टवो नमो नमस्तक्षभ्यो रथकारेभ्यष्टवो नमो नमः कुलारेभ्यः कर्मारेभ्यष्टवो नमो नमः पुञ्जिष्टेभ्यभ्यष्टवो नमो नमः कृषर्ध्वभ्यष्टवो नमो नमः मेघदभ्यस्मनिभ्यष्टवो नमो नमः स्वभ्यष्टपदिभ्यष्ट नमो भवानि च रुद्राणि च नमः सर्वाणि च पशुपतके च नमो नीलग्रीवाणि च श्रुतिकण्ठानि च नमः कवर्दिने सव्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च निर्विष्टाय च नमो मेघस्तमाशुभते च नमो ह्रस्वाय च वामनाय च नमो बृहते नवर्षीकसे च नमो वृद्धाय चाह्वने च नमो प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रिराय च शीभ्याय च नम ऊर्म्याय च नमस्रोजस्याय गद्भेभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पोड्भजाय च वरदाय च नमो मध्यमाय च गल्भाय च नमो लघन्याय च बुद्धिगाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः पुर्भर्याय च नमश्लोक्याय च वसान्याय च नमो वन्याय च श्रवाय च नम आशुषेणाय दाशुरथाय च नमः शूराय चिन्नते च नमो वर्मिणे च रोधने च नमो बिल्मिणे च वचने च नमः श्रुताय च श्रुतसेनाय च प्रहिताय च नमो निषङ्गिने ते रुधिमते च नमस्तीक्ष्णे शवे च विधने च नमः स्वायुधाय च नमः श्रुत्याय तपथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च वैषन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च नम ईद्भिगाय च दप्याय च नमो वात्याय च रेश्मिराय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय दारुणाय च नमः शङ्गाय च पदगे च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्द्रे हरीयसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे नमजोभवे च नमः शङ्कराय नमस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च नमः शुष्प्यारज भेन्यारज नमस्य गत्यारज प्रवाह्यारज नम इरण्यारज प्रवच्छारज नमः क्युगम् शिलारज क्षगणारज नमः कवर्दिने च पुलस्तरे च नमो गोष्ठ्यारज गृह्यारज नमस्तव्याग दगेह्याग नमः काट्यारज गह्वरेष्ठारज नमो कृतय्याग च नमः पागम् सव्यारज नमः शुष्क्यारज हरित्यागत नमो लोप्यारज लप्यारज नमः ऊर्व्यारज ऊर्म्यारज नमः पर्ण्यारज पर्णशद्यागत नमो वगुरमाणारज भिक्खरे नमः अक्षिरे प्रक्षिरे नमो वक्रिगेभ्यो देवानागम् नमो विक्षीणगेभ्यो नमो विचिन्
नम आमी वक्त्येभ्यः द्रापे अंधसस्पदे दरिद्रं नीललोहिता एषां वृषाणामेषां पशूनां माभैर्मारो एषां किञ्चनाममत् या ते रुद्रशिवातनोः शिवा विश्वाः भेषति शिवा रुद्रस्य भेषति ददानो मृडजीवसे इमागुं रुद्राज दपसे कपर्दिने क्षयद्वीराज प्रभरामहे वदिम् यथारशमदद्युपदेतस्पदे विश्वं पुष्टं रामे अस्मिन्नराधुरम् मृडानोरुद्रोदनोमयस्कृधिक्षगद्वीराज नमसा विधेमते यच्छन्दजोश्चमनुराजते विदारुदस्यावदवरुद्रप्रणीतौ मानो महान्तमुदमानोर्भगम् मानमुक्षन्दमुदमानमुक्षिदम् मानवधेः पितरम् मोदमातरम् मानस्तोकेतनदेवान आरुषिमानो कोशमानो अश्वेशुरीर्षः वीरान्मानो रुद्रभावितोऽवधीरः विस्मन्तो नमदा विधेमते आरात्ते गोग्धमुदपूर्षघ्ने क्षगद्वीराजम् नमस्मेते अस्तु रक्षादनो अधिदेव ब्रोह्यधादनः शर्म यच्छद्विवरः आह गुणिस्सुदङ्गर्तसुदयुमानम् मृगम् न भीममुपहत्तमुग्रम् मृणागरिते रुद्रस्तवानो अन्यन्ते स्पन्निपबन्धु सेनाः परिणो रुद्रस्त हेतुरवृणक्वरित्वेषस्य दुर्मतिरघाजोः अवस्थिरामघवद्भ्यस्तु नुष्पमीढ्भस्तो काकितनजार मृणिर मेढस्तमधिपदमधिपानस्तु मनाभवा परमे वृक्ष आगधन्निधारगत्यम् प्रसार आचरविनागम् बिभ्रदागहि विकिरदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकम् सुदाः सहस्राणि सहस्रधा वा भवोस्तव हेतुरः या सामीशा न भगवः पराचीना मुखाभिः सहस्राणि सहस्रिरो जने वधन्वानि जन्मसै अस्मिन्महट्टन्नवेन्दरिक्षे भवाभि नीलग्रीवाश्रिगण्ठा शर्वाभः क्षमादराः नीलग्रीवाश्रिगण्ठादिवकम् रुद्रा उपश्रिराः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतजोऽभिशिखासः कवर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु विपतोदनाः ये पथाम्बधिलक्ष्मणैलप्रदारव्युधः ये देयर्थानि प्रजनन्ति सृगावन्तो निषङ्गिणः येनावन्दश्चौरागम् दत्तलशारुद्राविदत्थिरे तेषागुम् सहस्रयोजने बहुन्वानि गन्मते समो रुद्रेभ्यो रे पृथिव्याय येन सविक्षेभ्यो दश प्रातेर्दश दक्षिणा दश प्रतीतेऽर्थोदीतेऽर्दशोर्ध्वास्तेभ्यो नमस्ते नोमणगन्तु तैलम् दुष्मोदश्च नो द्वेष्टिदम् भोजम् भे दधामि रामहेतुगन्धिमुष्टिवर्धनम्बन्धनान् मृत्योर्मुक्षीरमामृतात् यो रुद्रो अग्नौ यो अप्सुर ओषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राज नमो अस्तु समुष्टभिरस्वृतस्वधन्वायो विश्वस्य क्षगिरिभेषदस्य लक्ष्वा महेशो मनदाग रुद्रम् नमो अभ्यर्थेव वसुरम् दवस्य अयम् मे हस्तो भगवान् अजम् मे भगवत्सः अजम् मे विश्वभे एषजोऽजम् एते सहस्रमिदम् वाढामृत्यामृत्याजहन्तमे ग्नस्य मादजातुर्बालवरिरामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राजविष्टवे मृत्युर्मे पाहि सदा शिव अग्ना विष्णो सकाठसेमावर्धन्तु वाङ्गिरः ब्रह्मैर्वादेभिरागतम् वादष्टमे प्रथमष्टमे प्रगतिष्टमे प्रसृतिष्टमे भीतिष्टमे सुदुष्टमे स्वरष्टमे श्लोकष्टमे श्रावष्टमे श्रुतिष्टमे ज्योतिष्टमे सुभष्टमे प्राणष्टमे वानष्टमे व्यानष्टमे सुष्टमे आधीटञ्चमे वाक्षमे मनष्टमे दक्षष्टमे श्रोत्रञ्चमे दक्षष्टमे अनन्तम ओदष्टमे सहष्टम आगष्टमे जरादम आत्मादमे मनोष्टमे शर्मचमे वर्मचमेऽङ्गानितमे स्थानितमे परोगंशतमे शरीरानितमे ज्यैष्ठञ्चमाधिपत्यञ्चमे मञ्जुष्टमे भामष्टमेऽष्टमेऽम्भष्टमे महिवादमे वरिवादमे पृथिवादमे वष्मादमे द्राघुजाचमे वृद्धञ्चमे वृद्धिष्टमे श्रद्धातमे दगच्छमे धनन्तमे वशस्तमे द्विषिष्टमे क्रीडातमे मोदष्टमे धनिष्यमानन्दमे सोक्तञ्चमे सुकृतन्तमे वित्तन्तमे वेद्यन्तमे भूतन्तमे भविष्यत्तमे सुगन्तमे सुपठन्तमरुद्धन्तमरुद्धिष्टमे गुप्तन्तमे गुप्तिष्टमे मरिष्टमे सुमरिष्टमे
षष्टमे मयष्टमे प्रियन्तमे कामष्टमे कामष्टमे सौमनसष्टमे दन्तमे श्रेयष्टमे वस्यष्टमे गृहष्टमे भगष्टमे त्रिविणन्तमे धर्तादमे क्षेमष्टमे विष्टमे महष्टमे संविच्छमे गात्रन्तमे सोष्टमे प्रसोष्टमे दीर्घन्तमे मृदन्तमे मृदन्तमे रक्ष्मन्तमे नामयच्छमे देवादुष्टमे दीर्घादित्पञ्चमे न मित्रञ्चमे भरञ्चमे शगनञ्चमे सुषाजमे सुदिनञ्चमे ऊर्च्छमे सौनृताजमे वजष्टमे रसष्टमे घृतञ्चमे सद्भिष्टमे सपेदिष्टमे घृतिष्टमे वृष्टिष्टमे जैत्रञ्चम औद्भिद्यन्तमे रदिष्टमे राजष्टमे पुष्टन्तमे पुष्टिष्टमे विभुतमे प्रभुतमे बहुतमे भूरिष्टमे पूर्णदरन्तमे क्षजिष्टमे गौरवास्तमे नन्तमे क्षुत्समे यवाष्टमे माषाष्टमे निराष्टमे मुद्गाष्टमे खल्वाष्टमे गोधूमाष्ट मसुराष्टमे प्रियङ्गवष्टमेणवष्टमे श्यामागाष्ट नीवाराष्टमे अस्माकमे मृत्तिकाष्टमे गिरिरष्टमे पर्वताष्टमे दिगदाष्टमे वनस्पतयष्टमे हिरण्यञ्चमे यष्टमे सीसञ्चमे तपुष्टमे श्यामञ्चमे रोहञ्चमे अग्निष्टम आपस्तमे वीरुधस्तम ओषधिजष्टमे कृष्णवत्स्यन्तमे कृष्णवत्स्यन्तमे ग्राम पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिष्ठ मे भोजं च मे भोधिष्ठ मे वसु च मे कर्म च मे शक्तिष्ठ मेऽर्थश्च म एमश्च म इदिष्ठ मे गतिष्ठ मे अग्निष्टमरिन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च मरिन्द्रश्च मे इन्द्रश्च मे भूषा च म इन्द्रश्च मे बृहस्पतिस्थ म इन्द्रश्च मे मित्रस्थ म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे श्विनोतम इन्द्रष्टमे मरुदष्टम इन्द्रष्टमे विश्वेदमे देवा इन्द्रष्टमे पृथ्वीतम इन्द्रष्टमे अन्तरिक्षन्तमरिन्द्रष्टमे द्यौस्तमरिन्द्रष्टमे मोद्धाजमरिन्द्रष्टमे प्रजापतिष्टम इन्द्रष्टमे अगंसुष्टमे रश्मिष्टमे राभ्यष्टमेऽधिपतिष्टम उपागंसुष्टमे ऐन्द्रवादवष्टमे मैत्रावरुणस्तम आश्विनस्तमे पदप्रस्थानष्टमे शुक्रस्तमे मन्थेतम आग्रगणस्तमे वैश्वरेमस्तमे वैश्वानरश्चमरुदुग्रहास्तमे दिग्राह्याष्टम ऐन्द्राग्नस्तमे वैश्वरेमस्तमे मरुत्पदीराष्टमे माहेन्द्रस्तम आदित्यस्तमे सावित्रस्तमे पौष्णस्तमे पात्नीपदस्तमे हारिरोजनस्तमे यद्भष्टमे बरिहिष्टमे वेदिष्टमे धिष्ठिराष्टमे सुजस्तमे नमसास्तमे ग्रावाणस्तमे स्वरवस्तम उपनवास्तमे धिडवनेतमे द्रोणकलशस्तमे वारव्यानितमे भूतभृत्सम आधवनीयस्तम आग्नेयेद्धण्डमे हविर्धानन्दमे गृहास्तमे सुजस्तमे पुरोणाशास्तमे पितरास्तमे वभृतस्तमे त्वगाकारस्तमे अग्निष्टमे धर्मस्तमे अर्कस्तमे सूर्यस्तमे प्राणस्तमे पृथिवी समे दिदिष्टमे दिदिष्टमे द्यौष्टमे शक्वरी रङ्गुलज्योतिषस्तमे पन्तामृत्थमे सामजमे सोमष्टमे निदुष्टमे दीक्षादमे तपस्तमे ऋतुष्टमे मृदञ्चमे होरात्रिरोर्पृष्ट्या बृहद्रथन्दरे तमे यज्ञेन कल्पेद गर्भाष्टमे वत्साष्टमे त्रिविष्टमे त्रिवीतमे नित्यवाष्टमे वृन्दाविष्टमे वृन्दावीतमे त्रिवत्सप्तमे तुर्यवाष्टमे दुर्योहीतमे वष्ठवाच्चमे वष्ठौहीतम उक्षाजमे ऋषभष्टमे वेहच्चमे नड्वान्तमे धेनुष्टम आदुर्यज्ञेन कल्पदाम् प्राणो यज्ञेन कल्पदामपानो ज्ञानो यज्ञेन कल्पदाम् दक्षर्यज्ञेन कल्पदा विश्रोत्रम् यज्ञेन कल्पदाम् मनो यज्ञेन कल्पदाम् वाग्यज्ञेन कल्पदामात्मानिज्ञेन कल्पदा यज्ञो यज्ञेन कल्पदाम् एकादमे द्विसृष्टमे पञ्चदमे सप्ततमे नवतम एकादशतमे त्रयोदशतमे पञ्चदशतमे सप्तदशतमे नवदशतमनेकविगुंषदिष्टमे त्रयोविगुंषदिष्टमे पञ्चविगुंषदिष्टमे नवविगुंषदिष्टमनेकत्रिगुंषच्छमे त्रयस्त्रिगुंषच्छमे चतुःस्रष्टमेऽष्टौ समे द्वादशतमे षोडशतमे चतुर्विगुंषदिष्टमेऽष्टाविगुंषदिष्टमे द्वात्रिगुंषच्छमे चतुश्चत्वारिकम् षच्छमे अष्टाचत्वारिकम् षच्छमे द्वादश्चपदवश्चाविदश्चक्रतुर्चतुर्वर्तमोर्धाधनश्चाञ्जष्टभुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुत्थामदारिषकम् त्रिषत् विश्वे देवास्सोऽक्तवाजः पृथिवीमातम् मामाहिगुंसेर्मधुमनिष्ये मधुभक्ष्यामि मधुमदिष्यामि मधुमदीन् देवेभ्यो वाचमुद्यासकं शश्रोदेण्डाम् मनुष्येभ्यस्तम् मा देवा अवन्तु पितरो न मदन्तु
ओम शांति शांति शांति। सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद् स्वभौमिम् विश्वदावृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुषदेवेदकम् सर्वम् यद्भवदैनत्सभव्यम् उदामदत्वस्येषानः हिरण्येनादिरोहति एतावानस्य महिमा अतोऽद्याजागस्य पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोद्भवदयित्पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वम् व्यक्रामद शासनानुशने अभि तस्माद्विराडचारज विराजो अधिपूरुषः सजातो अत्यनिच्छिर पश्चाद्भो विपथो पुरः यत्पुरुषेण हविषा देवारज्ञमचन्वदा वसन्तो अस्यासीदाज्यम् हरेश्वरिद्भ्यश्चरद्भविः सप्तास्यादन्वरिधरः त्रिसप्तसमिधः कृताः देवायद्यज्ञम् तन्वानाः अबध्यन् पुरुषम् वशम् तैरज्ञम् बर्हिः प्रौक्त जातमग्रतः तेन देवा अजजन्त साध्यानिषदिष्ठने तस्माद्यज्ञात् सर्वहृदः सम्भृतम् बृहदाज्यम् अशोकस्तागश्चक्रैवारव्यान् आरण्यान् राम्याश्चने तस्माद्यज्ञात् सर्वहृदः रजः सामानजज्ञरे छन्दागुंसजज्ञरे तस्मात् रजस्तस्मादजाय तस्मादश्वादजायन्त एकेतो भजानदः तस्माज्जाता अजावजः यत्पुरुषम् व्यदधुः प्रतिधा व्यकल्पयन् मुखम् किमस्य कौ बाहू का भूरूपादावच्छेदे ब्राह्मणो अस्मुखमासीत् बाहोरादिन्यः कृतः पूर्वोदरस्य यद्वैश्यः पद्भ्यागुम् शूद्रो अजागत चन्द्रमानसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वाजुरजायत नाभ्या आसीदन्तरिक्षम् श्रीष्णाद्यौ समवर्तत पद्भ्याम् भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवचनगदास्ते धारा पुरस्ताद्रिमुदाधार शक्रप्रविद्वान् पृथुः सुरस्रः तमेवम् विद्वानमृतदिह भवति नान्यः पन्था अजनाद विद्यते यज्ञेन यज्ञमगजन्तदेवाः तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानस्ति यत्र पूर्वे साध्याः सन्ति देवाः अध्वः सम्भोधः पृथिवीरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेधि तत्पुरुषस्य विश्वमादानमग्रे वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृतदिह भवति नान्यः पन्था विद्यते जनाज प्रजापतिश्चरति गर्भे अन्तः अभिराजमानो बहुधा विजायते तस्य धीराः परिजानन्ति गौनिम् मरीचीनाम् पदविच्छन्ति वेधसः यो देवेभ्य आदपति यो दे पुरोहितः पूर्वो यो देवेभ्यो जातः नमोरुचाय ब्राह्मणे ऋतम् ब्राह्मन्दनगन्धः देवा अग्रे ददब्रुवन् यश्चैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वषे श्रीष्टते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनिषाणा अमुम् मनिषाणा सर्वम् मनिषाणा अच्छय्यो रावृणीमहे गादैयज्ञाना दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ओर्धन्तिकादवेदनम् शन्नो अस्तु द्विपदे चन्दुष्पदे ॐ शान्तिश्शान्तिश्शान्तिः जातवेदसे सुनवाम सोममराति रतो निरः दिवेदः सनः परिषदति दुर्गाणि विश्वानावेव सिन्धुन्दुरिजात्यग्निः
कामद्यवर्णान्नपसाज्जलन्तीम् वैरोदनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीकुम् शरणमहम् प्रपद्ये सुतरसितरसे नमः अग्ने त्वम् वानरानुभ्यो अस्मान् स्वस्तिभिरिति दुर्गाणि विश्वा भूष्टपृथ्वी बहुलान उर्वी भवादोकागृतनिराजणीयोः विश्वानिनो दुर्गः जाजवेजस्सिन्धुन्ननावादुरिरादिवर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकम् बोध्यविजाजनूनाम् ृतनादिदकम् सहमानमुग्रमग्निकम् वयमवरमात्सधस्थात् सनः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरिताग्निः प्रत्वमपि कवीड्यो अध्वरेषु सनात्महो दानव्यस्तु सत्यै स्वाञ्चाग्ने दुनवम् विप्रजस्वा स्वभ्यञ्च सौभगमादिदस्व गोभिर्जुष्टमतिजो निषिक्तम् दवे एन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमभि संवसा नो वैष्णवैर्लोक इह मादगन्दा कात्यादिनाद विद्महे कन्यकुमार धीमहि तन्नो दुर्ग्यः प्रचोदिराद हिरण्यवर्णाम् हरिणीम् सुवर्णरजरसृजा चन्द्राम् हिरण्मदीम् लक्ष्मीम् जाजवेदो महावह ताम् महावह जाजवेदो लक्ष्मीमनवकामिनीम् यस्याम् हिरण्यम् विन्देरङ्गावः सम्पुरुषानहम् अश्वपूर्वाम्बसमध्याम् हद्दिनाद प्रबोधिनीम् श्रियम् देवीमुपःपदे श्रीर्मा देवी दुषताम् ताम् सोऽस्मिताम् हिरण्यप्रागारामार्द्राम् ज्वलन्तीम् दृप्ताम् दर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् दामिहापःपदे श्रियम् चन्द्राम् प्रभासाङ्गिषदा ज्वलन्तीम् श्रियल्लोके देवदुष्कामुदाराम् ताम् पद्मिनीवीम् शरणमहम् प्रपद्ये लक्ष्मीर्मेण श्रताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तमवृक्षोऽथ बिल्वः तत्तफलानि तपसानुदन्तमाजान्तराजाश्च वाक्या अलक्ष्मीः उपैतमाम् देवसखः कीर्तिष्टमणिनाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे स्वप्रिपासावलाञ्जेष्ठामलक्ष्मीर्नाशराम्यहम् अभूतिमसवृद्धिन्द सर्वान्निर्णुत मे गृहात् गन्धद्वारान्द्राधर्षान्नित्यमुष्टाङ्गरीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहापःपरे श्रीरम् मनसः काममागोदिम् वादः सत्यमशीमहे पशूनाम् रूपमन्नस्य मलिश्रीश्वगताङ्गिषः कर्दमेन प्रलाभूतामपि सम्भवकर्दमा श्रिरम् वासजमे कुले मातरम् पद्ममालिने आपःसृजन्तस्तिग्धानि जिक्लीतपसमे गृहे निच देवीम् मातरम् श्रियम् वासज मे कुले आर्द्राम् पुष्करिणीम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मरीम् लक्ष्मीम् जाजवेदो महावः आर्द्राय यः करणीयष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मरीम् लक्ष्मीम् जाजवेदो महावः ताम् महावह जाजवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽश्वान्विन्देनम् पुरुषानहम् महादेव्यै त विद्महे विष्णुपत्यै त धीमहे तन्नो लक्ष्मीः प्रचोदरात् आभिर्गेर्भिरयदतो न ऊनमाप्याजय हरिवो वर्धमानः भाजो अभवे श्यामा ब्रह्म प्रावादिष्मदन्नो महासीद ॐ शान्ति शान्ति शान्तिः हरिः ॐ आहुतो रोचते रोचत आहुतः आहुत इत्याहुतः
उतत्वात्पोतो तत्त्वा त्वाधीतजो अधीतजस्त्वात्माधीतजाः धीतजो मम धीतजो अधीतजो मम गिरो गिरो मम गिराः गिरो वर्धन्तु वर्धन्तु गिरो गिरो वर्धन्तु वर्धन्तु विश्वः विश्वः वर्धन्तु वर्धन्तु विश्वः विश्वहेति विश्वः अग्ने सक्षस्य सक्षस्याग्ने सक्षस्य सक्षस्य बोधि बोधि सक्षस्य सक्षस्य बोधि बोधिनो नो बोधि बोधिनः न इति नः यदग्ने यद्यदग्ने अग्ने स्याम स्यामग्ने स्याम स्यामहमहं स्याम स्यामहम् अहं त्वं त्वमहमहं त्वं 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 तुम्बा वा त्वं तुम्बा वा घघ वा घ घास्या घघास्याः स्या अहमहं स्यास्या अहम् अहमित्यहम् स्तुष्टे ते स्तुष्टे ते सत्याः सत्यास्ते ते सत्याः सत्या इहेह सत्याः सत्या इह इहाशिष आशिष इहेहाशिषाः आशिष इत्याशिषाः वसुरुपसुपतिर्वसुपतिर्वसुरुपसुरुपसुपतिः वसुपतिर्हे वसुपतिर्वसुपतिर्हे वसुपतिरिति वसुपतिः हिकं गम्भिः कम् कमस्यसि कं कमसि अस्यग्नेऽग्नेऽस्यस्यग्ने अग्ने विभापसुरभिभापसुरग्नेऽग्ने विभापसुः विभापसुरिति विभापसुः स्यामते ते स्यामस्यामते ते सुमतौ सुमतौ ते ते सुमतौ सुमतावप्यपि सुमतौ सुमतावपि सुमताविति सुमतौ अपीत्यपि अग्ने धृतप्रताज धृतप्रताजाग्ने अग्ने धृतप्रताज धृतप्रताजते ते धृतप्रताज धृतप्रताजते धृतप्रताजेति धृतप्रताज ते समुद्राजे एव समुद्राजे एव ते समुद्राजे एव समुद्राजे एव सिन्धवस्सिन्धवः समुद्राजे एव समुद्राजे एव सिन्धवः समुद्राजे वेति समुद्राज इव सिन्धव इति सिन्धवः गिरो वाश्रासो वाश्रासो गिरो गिरो वाश्रासाः वाश्रास ईरत ईरते वाश्रासो वाश्रास ईरते ईरत इति ईरते युवानं विष्पतिं विष्पतिं युवानं युवानं विष्पतिं विष्पतिं कपिं कपिं विष्पतिं विष्पतिं कपिं कपिं विश्वादं विश्वादं कपिं कपिं विश्वादं विश्वादं पुरुपेपसं पुरुपेपसं विश्वादं विश्वादं पुरुपेपसं विश्वादमिति विश्वादं पुरुपेपसमिति पुरुपेपसम् अग्निं शुम्भामि शुम्भाम्यग्निमग्निं शुम्भामि शुम्भामि मन्मभिर्मन्मभिः शुम्भामि शुम्भामि मन्मभिः मन्मभिरिति मन्मभिः यज्ञानाम् रथ्य रथ्य यज्ञानाम् यज्ञानाम् रथ्य रथ्य भजं भजं रथ्य रथ्य भजं भजं तिक्भजं भाज तिक्भजं भाज भजं भजं तिक्भजं भाज तिक्भजं भाज वीळवे वीळवे तिक्भजं भाज तिक्भजं भाज वीळवे तिक्भजं भाजेति तिक्भजं भाज वीळव इति वीळवे स्तोमैर्षेमेषेमस्तोमै स्तोमैर्षेम इषेमाग्नजेऽग्नज इषेमेषेमाग्नजे अग्नज इत्यग्नजे अजमग्नेऽग्नेजमजमग्ने अग्ने त्वे त्वे अग्नेऽग्ने त्वे त्वे अप्यपि त्वे त्वे अपि त्वे इति त्वे अपि चरिता चरिताप्यपि चरिता चरिता भूतु भूतु चरिता चरिता भूतु भूतु सञ्च सञ्च भूतु भूतु सञ्च सञ्चेति सञ्च तस्मै पापकमृळय धीरो हि धीरो धीरो हि ह्यस्यसि हि ह्यसि अस्यद्वसदद्वसदस्यस्यद्वसत् अद्वसद्विप्रो विप्रो अद्वसदद्वसद्विप्राः अद्वसदित्यद्वसत् विप्रोदन विप्रो विप्रोन न जाग्रविर्जाग्रविर्न जाग्रभिः जाग्रविस्सदा सदा जाग्रविर्जाग्रविस्सदा सदेति सदा
అగ్నే దీతజసి దీతజస్యగ్నే దీతజసి దీతజసి జ్యభిజ్యభి దీతజసి దీతజసి జ్యభి జ్యభీతి పురాగ్నే అగ్నే పురా పురాగ్నే అగ్నే దురితేభ్యో దురితేభ్యో అగ్నే అగ్నే దురితేభ్యః దురితేభ్యః పురా పురా దురితేభ్యో దురితేభ్యః పురా దురితేభ్య ఇతి దుః ఇతేభ్యః పురా వృద్ధ్రేభ్యో వృద్ధ్రేభ్యః పురా పురా వృద్ధ్రేభ్యః వృద్ధ్రేభ్యః కవే కవే వృద్ధ్రేభ్యో వృద్ధ్రేభ్యః కవే కవ ఇతి కవే ప్రణో నః ప్రప్రణాః న ఆజురాజుర్నో న ఆజూః ఆజుర్వసో వసవాజురాజుర్వసో వసో తిర తిర వసో వసో తిర వసో ఇతి వసో తిరేతి తిర ఆ ఘఘ ఘ ఘాజే జే ఘఘాజే జే అగ్నిమగ్నిం జే జే అగ్నిం అగ్నిమింధత ఇంధతే అగ్నిమగ్నిమింధతే ఇంధతే స్తృణంతి స్తృణంతి ఇంధత ఇంధతే స్తృణంతి శృణంతి బర్హిర బర్హి స్తృణంతి స్తృణంతి బర్హి బర్హిరా ఆరుఢక ఆరుఢక్ బర్హిర బర్హిరా ఆరుఢక్ ఆరుఢకిత్యా ఆరుఢక్ జ్యేషామింద్ర ఇంద్రో జ్యేషాంజ్యేషామింద్రా ఇంద్రో జుబాజుబేంద్ర ఇంద్రో జుబా జుబా సఖా సఖా జుబా జుబా సఖా సఖేతి సఖా బృహన్నితి బృహన్ బృహన్నిత ఇది ఇద్భ ఇది దిద్భ ఇద్భ ఏషామేషామిద్భ ఇద్భ ఏషాం ఏషాం భూరి భూర్జేషామేషాం భూరి భూరిశస్తం శస్తం భూరి భూరిశస్తం శస్తం పృథుః పృథుః శస్తం శస్తం పృథుః పృథుస్వరు స్వరు పృథుః పృథుస్వరూ స్వరురితి స్వరూ జ్యేషామింద్రోజుబాసఖా అయుద్ధ ఇది దయుద్ధోయుద్ధ ఇత్ ఇద్యుధా జుధేదిద్యుధా యుధా వృతం వృతై యుధా యుధా వృతం వృతం శూరశూరో వృతం వృతం శూరా శూర ఆజత్యజత్యాశూరశూర ఆజతి ఆజతి అజతి సత్వభిః సత్వభిరజత్యజతి సత్వభిః సత్వభిరితి సత్వభిః యేషామింద్రో ఆ బుందం బుందమా బుందం బుందం వృత్ర వృత్ర బుందం బుందం వృత్ర వృత్ర తదే తదే వృత్ర వృత్ర తదే వృత్రహేతి వృత్ర తదే జాతో జాతో తదే తదే జాత జాత పృచ్ఛత్ పృచ్ఛత్ జాతో జాత పృచ్ఛత్ పృచ్ఛద్వి విపృచ్ఛత్ పృచ్ఛద్వి విమాతరం మాతరం విమాతరం మాతరమితి మాతరం క ఉగ్రా ఉగ్రాహ్కేక ఉగ్రాహ ఉగ్రాహ్కేక ఉగ్రా ఉగ్రాహ్కే కేహ హకే కేహ అశృణ్బిరే శృణ్బిరే హ శృణ్బిరే శృణ్బిర ఇది శృణ్బిరే ప్రతిత్వా త్వా ప్రతి ప్రతిత్వా త్వా శబసి శబసీ త్వా ఆత్వా శబసి శబసేవదద్వదచ్చబసే శబసేవదత్ వదద్గిరౌ గిరౌ వదద్వదద్గిరౌ గిరావప్సోప్సో గిరౌ గిరావప్సాః అప్సో ననాప్సోప్సో నజోధిషద్యోధిషన్ననజోధిషత్ యోధిషదితి యోధిషత్ యస్తే తేజోయస్తే తే శత్రుత్వం శత్రుత్వం తే తే శత్రుత్వం శత్రుత్వమా ఆచక ఆచకే శత్రుత్వం శత్రుత్వమా ఆచకే శత్రుత్వమితి శత్రుత్వం ఆచక ఇత్యాచకే ఉతత్వం తముతో తత్వం త్వం మఘవన్ మఘవం స్త్వం త్వం మఘవన్ మఘవన్ శృణు శృణు మఘవన్ మఘవన్ శృణు మఘవన్నితి మఘవన్ శృణుజోజశృణు శృణుజ జస్తే తేజోజస్తే తే వష్టి వష్టి తే వష్టి వష్టి బవక్షి బవక్షి వష్టి వష్టి బవక్షి బవక్షి తద్వక్షి బవక్షి తత్ తదితి తత్ యద్వీళజా ఆసి వీళజా ఆసి యద్వీళజా ఆసి వీళజా ఆసి వీళ్ళు వీళ్ళు వీళజా ఆసి వీళజా ఆసి వీళు వీళ్ళు తద్వీళు వీళు తత్ తదితి తత్ యదాజి మాజిం యద్యదాజిం ఆజింజాతి జాత్యాజి మాజింజాతి జాత్యా ఆజికృద ఆజికృద్యాతి జాత్యా ఆజికృత ఆజికృతింద్ర ఇంద్ర ఆజికృద ఆజికృతింద్రా ఆజికృతిత్యా ఆజికృత ఇంద్రస్వశ్వజుస్వశ్వజురింద్ర ఇంద్రస్వశ్వజుః
स्वस्वजुरुपोपस्वस्वजुस्वस्वजुरुप स्वस्वजुरिति स्वस्वयो उपेत्युप रथितमो रथीनाम् रथीनाम् रथितमो रथितमो रथीनाम् रथितम इति रथिनामिति रथिनाम् वीषु सुविभीषु सुविश्वा विश्वासु सुविश्वाः विश्वा अभिजुजो अभिजुजो विश्वा विश्वा अभिजुजाः अभिजुजो वज्रिन् वज्रिन् अभिजुजो अभिजुजो वज्रिन् अभिजुज इत्यभिजुजाः वज्रिन् विश्वग् विश्वग् वज्रिन् वज्रिन् विश्वग् विश्वग्यथा यथा विश्वग् विश्वग्यथा यथा बृह बृह यथा यथा बृह बृहेति बृह भवानो नो भव भवानः नः सुश्रवस्तमः सुश्रवस्तमो नो नः सुश्रवस्तमः सुश्रवस्तम इति सुश्रवाः तमः अस्माकं सुस्वा अस्माकमस्माकं सु सुरथं रथं सुतुरथं रथं पुरः पुरो रथं रथं पुरः पुर इन्द्र इन्द्रः पुरः पुर इन्द्राः इन्द्रः कृणोतु कृणोत्विन्द्र इन्द्रः कृणोतु कृणोतु सातजे सातजे कृणोतु कृणोतु सातजे सातज इति सातजे नयञ्जन्दनजं जन्धोर्पन्ति धोर्पन्ति जञ्जन्धोर्पन्ते धोर्पन्ति धूर्तजो धूर्तजो धूर्पन्ति धूर्पन्ति धूर्तजाः धूर्तज इति धूर्तजाः वृज्यामते ते वृज्याम वृज्यामते ते परिपरिते ते परि परिद्विषोद्विषः परिपरिद्विषाः विषोरमरन्द्विषोद्विषोरम् अरन्ते ते रमरन्ते ते शक्रशक्रते ते शक्रा शक्रदावने दावने शक्रशक्रदावने दावन इति दावने गमे मेचित् गमेम गमे मेत् इदिन्द्रेन्द्रेदिन्द्र इन्द्रगोमतो गोमत इन्द्रेन्द्रगोमतः गोमत इति गोमतः हरिः ओम्। शान्तकल्याणगुणशालिनीं शान्तकल्याणगुणशालिनीं शान्त्यतीत
शान्तकल्याण गुणशालिनीं शान्त्यतीत कलास्वरूपिणी माधुर्य गाना मृत मोदिनी चिदंबरपुरीश्वरीं चिदग्निकुण्डसम्भूतसकलेश्वरी चिदंबरपुरीश्वरीं चिदग्निकुण्डसम्भूतसकलेश्वरीं शिवकामेश्वरीं चिन्तयेऽहं शृङ्गाररससम्पूर्णकरीं शिव कामेश्वरीं चिन्तये स्फटिकसच्छाय तनुराधृतकच्छपी गच्छ स्फटिकसच्छाय तनुराधृतकच्छपी वाचामधीश्वरी देवी वाचमच्छां प्रयच्छतु गच्छ स्फटिकसच्छाय तनुराधृतकच्छपि वाचामधीश्वरी देवी वाचमच्छां प्रयच्छतु मङ्गलकरतुङ्गातटसुन्दर मन्दिरनिवासिनी वाणी हृदया मुनि हृदयाब्जस्थिरनिलया सा तनोतु भद्राणी मङ्गलकरतुङ्गातटसुन्दर मन्दिरनिवासिनी वाणी सदया मुनि हृदयाब्जस्थिरनिलया सा तनोतु भद्राणी अखिल भुवनावलम्बा मानन भासित पूर्णशशिबिम्बा अधरद्युतिजितबिम्बामवलम्बे शारदाभिधामम्बाम् अखिल भुवनावलम्बाम् आनन भासित पूर्णशशिबिम्बाम् अधरद्युतिजितबिम्बामवलम्बे शारदाभिधामम्बाम् अमिताश्रितानुकम्प अतनुतनु कान्तिविजितशतशम्पाम् आदृत सकल निलिम्पामहमीदेशमितभक्तकृतम्पाम् अमिताश्रितानुकम्पाम् अतनुतनु कान्तिविजितशतशम्पाम् आदृत सकल निलिम्पामहमीदेशमितभक्त विधिमुखसौघकपोतीमधिहृदयं भाविता मुनिश्रेष्ठैर
धीरेवतांच वाचान्निधिमनीषम् भावयामि करुणाया विधिमुखसौधकपोतीमधिहृदयम् भावितां मुनिश्रेष्ठैरधिदेवतांच पाचान्निधिमनीषम् भावयामि करुणाया कविलोकभागधेयं किंचन मुनिमानसैकभजनीयम् श्रीशारदाभिधेयं किञ्चित् फलदायि वस्तु तद्ध्येयम् कविलोकभागधेयं किंचन मुनिमानसैकभजनीयम् श्रीशारदाभिधेयं चिन्तित फलदायि वस्तु तद्ध्येयम् भवदावकीलमाला पदितप्तानां पदैकशरणानाम् अवदात पद्मनिलया शिवदास्माकम् तनोतु कुशलानि भवदावकीलमाला पदितप्तानां पदैकशरणानाम् अवदात पद्मनिलया शिवदास्माकं तनोतु कुशलानि निष्कामसजनसेव्यां पुस्तकहस्तां प्रशस्तफलदात्रीं निस्तुलशुभतरकीर्तिं यस्तभरोऽहं भजामि वा मूर्तिम् निष्कामसजनसेव्यां पुस्तकहस्तां प्रशस्तफलदात्रीं निस्तुलशुभतरकीर्तिं यस्तभरोऽहं भजामि वा मूर्तिम् श्रीशङ्करार्य सद्गुरु सम्पूजित चरणपङ्कजां देवीम् आशंसितार्थदात्री मनवरतम् चिन्तयामि स्थितगात्रीम् श्रीशङ्करार्य सद्गुरु सम्पूजित चरणपङ्कजां देवीम् आशंसितार्थदात्री मनवरतम् चिन्तयामि सिद्धगात्रीमाशंसितार्थदात्री अनवरतम् चिन्तयामि सिद्धगात्रीमाशंसितार्थदात्री अनवरतम् चिन्तयामि सिद्धगात्रीमानवरतम् चिन्तयामि सिद्धगात्री अनवरतम् चिन्तयामि सिद्धगात्री शारदाम्ब शरदिन्दुनिधाननाभासित निखिलदिगन्ते शारदाम्ब शरदिन्दुनिधाननाभासित निखिलदिगन्ते पारदे भवमहाजलराशे पावय मां विजितान्ते पारदे भवमहाजलराशे पावय मां विजितान्ते
నిఖిల దిగం దంతకాంతి జిత కుంద సుమే దంతకాంతి జిత కుంద సుమే దంతకాంతి జిత కుంద సుమే వర కుంతల నిర్ధృత భృంగే దంతకాంతి జిత కుంద సుమే వర కుంతల నిర్ధృత భృంగే శాంత చిత్త జన సంతత కుంతిత కోటి చంద్ర సదృశ శాంత చిత్త జన సంతత కుంతిత కోటి చంద్ర సదృశ శారదాంబ శరదిందు నిభానన భాసిత నిఖిల దిగంతి పాదనం వ్రజన వాంఛిత పూరణ నిర్జిత నందన పల్లికే పాదనం వ్రజన వాంఛిత పూరణ నిర్జిత నందన పల్లికే మాధవేశ్వసన గర్భని బరణ దక్ష మనోహర మాధవేశ్వసన గర్భని బరణ దక్ష మనోహర ఋష్య శృంగ పుర వాస విలోలే వశ్య యంత్ర ఋష్య శృంగ పుర వాస విలోలే వశ్య యంత్ర శృంగ పుర వాస విలోలే వశ్య యంత్ర సదృశాస్య పశ్య రంధ్రిషు కరే బహూతి సూత కశ్యపాది సమూపాస్య పశ్యదంగ్రిషు గదేవభూతి సూత కశ్యపాది సముపాస్యే శారదాంబ శరదిందు నిభానన భాసిత నిఖిల దిగం తే పారదే భవ మహాజన రాశి పావయమా నిధికాంతే శారదా
In the service of Their Holiness, Jagatguru Sri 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 Bharati Tirtha Mahaswamiji, Sri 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 Vidushekara Bharati Mahaswamiji, Polishetty Somasundaram Group of Companies, Guntur, represented by Polishetty Sri Hari Prasad Rao, Polishetty Shyam Sundar. என் பையனுக்கு ஒரு நல்ல ஸ்கூல், சீக்கிரமா வீடு வாங்கணும், சொந்தமா ஒரு ஃபேக்டரி, மை வெரி ஓன் ஐடி கம்பெனி, எஸ்இஜிஸ், பிரிட்ஜஸ், ஸ்போர்ட்ஸ், எத்தனை கனவுகள். கோரமண்டல் சூப்பர் பவர், எண்ணற்ற கனவு கோட்டைகளை நிஜ கோட்டைகளாக மாற்ற உறுதியான ஒரு சிமெண்ட். கோரமண்டல் சூப்பர் பவர். Swarnalayam, senior citizen Illam, phase 2, Coimbatore. Fully furnished pure vegetarian individual villas with 24 hours medical facility. For more details, contact 912-352-4065. Deviga Amsangal Narendra Ram Raj பஞ்சகட்ச வேஷ்டிகள். என்ன மாமா ஆச்சரியமா இருக்கு, பெரிய வீடு கட்டிட்ட, ஒரே வாட்டி ரெண்டு கல்யாணத்தை வச்சுக்கிட்ட, செலவு எப்படி பண்ற? 91ல எப்ப கோதாவரி HDPE பைப்புக்கு மாறினேனோ அப்பவே என் வாழ்க்கை மாறி போச்சு. கோதாவரி ஸ்பிரிங்க்லர்ஸ் மற்றும் ட்ரிப்போட விவசாயம் ஆரம்பிச்சு விளைச்சல் 1:2 ஆயிடுச்சு. இதெல்லாம் கோதாவரி பாலிமர்ஸோட மகிமை. கோதாவரி பாலிமர்ஸ் நல்லதுல இருந்து சிறந்ததற்கு. They were killing 5-6 weeks old broiler chickens. Some of them were suffering, some chicken's eyes were bulged out. We can end this misery by leaving animals off your plate. Go vegan. Pavitram Senior Living, Independent Villas at Coimbatore. Pavitram Senior Living by Veera Raghavan and Company. ನಾವು ಪ್ರತಿಯೊಬ್ಬರೂ ರಾಮನ ಆರಾಧನೆಯನ್ನು ಮಾಡ್ತೀವಿ, ಶ್ರೀರಾಮಚಂದ್ರ ಸ್ವಾಮಿ ಪೂಜೆಯನ್ನು ಮಾಡ್ತೀವಿ, ದೇವಸ್ಥಾನವನ್ನು ಕಟ್ತೀವಿ, ದೇವಸ್ಥಾನದಲ್ಲಿ ವಿಶೇಷವಾಗಿ ಪೂಜೆಯನ್ನು ಮಾಡ್ತೀವಿ, ಪ್ರತಿ ವರ್ಷ ರಾಮನವಮಿ ಉತ್ಸವಗಳನ್ನು ವಿಶೇಷವಾಗಿ ಮಾಡ್ತೀವಿ, ಮಕ್ಕಳಿಗೆ ರಾಮನ ಹೆಸರನ್ನು ಇಟ್ಕೊಳ್ತೀವಿ. ಕೆಲವೊಂದು ಸಲ ಮಕ್ಕಳಿಗೆ ಒಂದು ಎಲ್ಲೋ ಬೇರೆ ಹೆಸರಿಟ್ಟರು ಅದರಲ್ಲಿ ರಾಮ ಅಂತ ಒಂದು ಪದವನ್ನಾದರೂ ಸೇರಿಸ್ತೀವಿ. ಯಾಕಂದರೆ ಆ ರಾಮನ ಹೆಸರಿರಬೇಕು, ರಾಮ ನಮ್ಮೆಲ್ಲರ ಆರಾಧ್ಯ ಆರಾಧ್ಯನಾದ ಭಗವಂತ, ಆಗ ರಾಮನ ಹೆಸರನ್ನು ಮಕ್ಕಳಿಗೆ ಇಡಬೇಕು ಅಂತ ಆ ಒಂದು ಉದ್ದೇಶದಿಂದ ಎಲ್ಲೋ ಒಂದು ಹೆಸರು ರಾಮ ಅನ್ನುವ ಎರಡು ಅಕ್ಷರಗಳನ್ನಾದರೂ ನಾವು ಸೇರಿಸುವುದುಂಟು. ಅದಕ್ಕೆ ಮಕ್ಕಳಿಗೆ ನಾವು ರಾಮ ಅಂತ ಹೆಸರಿಡ್ತೀವಿ. ರಾಮನಾಮವನ್ನು ಉಚ್ಚಾರಣೆ ಮಾಡಿದರೆ ಅದರಿಂದ ಎಷ್ಟೋ ಪುಣ್ಯ ಇದೆ. ನಾವು ಮಕ್ಕಳಿಗೆ ರಾಮನಾಮವನ್ನು ರಾಮ ಅಂತ ಹೆಸರನ್ನಿಟ್ಟರೆ ಆ ಮಕ್ಕಳನ್ನು ನಾವು ಕರೆಯುವ ಹೊತ್ತಿಗೆ ರಾಮ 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 ಅಂತ ಕರೀತೀವಿ. ಆ ಥರ ನಮ್ಮ ಬಾಯಿಯಿಂದ ರಾಮನ ಹೆಸರು ಬಂದರೂ ಸಹ ಅದರಿಂದ ನಮಗೆ ಎಷ್ಟೋ ಪುಣ್ಯವನ್ನು ಸಿಗುತ್ತೆ, ಪುಣ್ಯ ಪ್ರಾಪ್ತ ಆಗುತ್ತೆ. ದೇವಾಲಯದ ನಿರ್ಮಾಣ ಕಾರ್ಯವು ಆರಂಭವಾಯಿತು, ನಡೀತಾ ಇದೆ, ಅದು ಇನ್ನು ಕೆಲವೇ ಕೆಲವು ವರ್ಷಗಳಲ್ಲಿ ಸಮಾಪ್ತಿ ಆಗಲಿದೆ. ಆ ಸಂದರ್ಭದಲ್ಲಿ ದೇವಸ್ಥಾನ ನಿರ್ಮಾಣವಾದ ಮೇಲೆ ಅಲ್ಲಿ ದೇವರ ಪ್ರತಿಷ್ಠಾ ಕುಂಭಾಭಿಷೇಕ ಕಾರ್ಯಕ್ರಮವು ಆಗಲಿದೆ. ಈ ಒಂದು ಸಂದರ್ಭವನ್ನು ದೃಷ್ಟಿಯಲ್ಲಿಟ್ಟುಕೊಂಡು ಈ ಒಂದು ಅಂದರೆ ಮುಂದೆ ನಡೆಯತಕ್ಕಂತಹ ರಾಮದೇವರ ಪ್ರತಿಷ್ಠಾ ಕುಂಭಾಭಿಷೇಕ ಕಾರ್ಯಕ್ರಮವನ್ನು ದೃಷ್ಟಿಯಲ್ಲಿಟ್ಟುಕೊಂಡು ಈಗ ಈ ಶ್ರೀರಾಮಾಮೃತ ತರಂಗಿಣಿ ಎಂಬ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭ ಮಾಡಿರುವುದು ಅತ್ಯಂತ ಸಂತೋಷಕರವಾದಂತಹ ಒಂದು ವಿಷಯ. ಈ ಕಾರ್ಯಕ್ರಮದ ಮುಖ್ಯವಾದ ಉದ್ದೇಶವೇನು ಅಂತ ಕೇಳಿದರೆ, ಆ ಮುಂದೆ ನಡೆಯತಕ್ಕಂತಹ ಕುಂಭಾಭಿಷೇಕ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ನಮ್ಮ ದೇಶದ ಪ್ರತಿಯೊಬ್ಬ ಆಸ್ತಿಕನೂ ಸಹ ಭಾಗವಹಿಸಿದಂಗೆ ಆಗಬೇಕು, ಭಾಗವಹಿಸಿದಂತೆ ಆಗಬೇಕು. ಯಾಕೆಂತಂದರೆ ಆ ಸಂದರ್ಭದಲ್ಲಿ ಯದ್ಯಪಿ ಎಲ್ಲರೂ ಸಹ ಅಲ್ಲಿಗೆ ಹೋಗಿ ಇರುವುದಕ್ಕೆ ಸಾಧ್ಯವಾಗುವುದಿಲ್ಲ, ಎಷ್ಟು ಕೋಟಿ ಜನ ಇದ್ದಾರೋ ಅಷ್ಟು ಜನ ಅಲ್ಲಿಗೆ ಹೋಗಿ ಆ ಸಂದರ್ಭದಲ್ಲಿ ಇಲ್ಲಿಕ್ಕೆ ಸಾಧ್ಯವಾಗುವುದಿಲ್ಲ. ಹಾಗಾಗಿ ಆ ಸಂದರ್ಭದಲ್ಲಿ ದೇವರಿಗೆ ಯಾವ ಪವಿತ್ರವಾದ ಜಲದಿಂದ ಅಭಿಷೇಕವನ್ನು ಮಾಡ್ತಾರೋ ಆ ಸಮಸ್ತ ಜಲವನ್ನು ಅಂತಹ ಸಂದರ್ಭದಲ್ಲಿ ದೇವರಿಗೆ ಅಭಿಷೇಕಕ್ಕಾಗಿ ವಿನಿಯೋಗ ಮಾಡುವಂತಹ ಜಲವನ್ನು ಈಗಲೇ ಸಂಗ್ರಹ ಮಾಡಿ ನಮ್ಮ ದೇಶದಲ್ಲಿರುವಂತಹ ಪವಿತ್ರವಾದ ನದಿಗಳಿಂದ ಆ ಜಲವನ್ನು ಸಂಗ್ರಹ ಮಾಡಿ ಆ ಜಲವನ್ನು ಒಂದೊಂದು ಊರಿಗೂ ಈಗ
ಆವಾಗ ಅವರು ಮಾತನಾಡುವಾಗ ಹೇಳಿದರು, ಸುಮಾರು 1 ಕೋಟಿ ಮನೆಗಳಿಗೆ ತಲುಪಿಸಬೇಕು ಎಂಬತಕ್ಕಂತಹ ಒಂದು ಅಭಿಪ್ರಾಯ ಮನಸ್ಸಿನಲ್ಲಿದೆ. ಅದರಂತೆ ಒಂದೊಂದು ಅಗ್ರಹಾರಕ್ಕೂ, ಒಂದೊಂದು ಊರಿಗೂ, ಹಳ್ಳಿಗೂ ತಗೊಂಡು ಹೋಗಿ ಒಂದೊಂದು ನಗರಕ್ಕೂ ಇಲ್ಲಿ ಯಾವ ವಿಧವಾದಂತಹ ಭೇದವೂ ಇಲ್ಲದೆ ಪ್ರತಿಯೊಂದು ಕಡೆಗೂ ಅದನ್ನು ತಗೊಂಡು ಹೋಗಿ ಇಲ್ಲಿ ಯಾವ ವಿಧವಾದಂತಹ ಜಾತಿ ಮತ ಭೇದ ಇಲ್ಲ, ಪ್ರತಿಯೊಬ್ಬರೂ ಸಹ ಈ ಒಂದು ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗವಹಿಸಬಹುದು, ಅದಕ್ಕಾಗಿ ಈ ಒಂದು ಕಾರ್ಯಕ್ರಮವನ್ನು ಮಾಡಬೇಕು ಅಂತ ಸಂಕಲ್ಪ ಮಾಡಲಾಗಿದೆ. ಅದರಂತೆ ಈ ಕಾರ್ಯಕ್ರಮವನ್ನು ಮಾಡ್ತಾ ಇರುವುದು ಇದು ಅತ್ಯಂತ ಸಂತೋಷಕರವಾದಂತಹ ಒಂದು ವಿಷಯ. ಹಾಗಾಗಿ ಇಂತಹ ಒಂದು ಒಳ್ಳೆಯ ರೀತಿಯಾದ ಕಾರ್ಯಕ್ರಮಗಳನ್ನು ಇದೇ ರೀತಿಯಾಗಿ ನಮ್ಮ ಸನಾತನ ಧರ್ಮಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತಹ ಮತ್ತು ನಮ್ಮ ಸಂಸ್ಕಾರಗಳನ್ನು ಮಕ್ಕಳಲ್ಲಿ ಮತ್ತು ಜನರಲ್ಲಿ ಇನ್ನೂ ಹೆಚ್ಚಾಗಿಸುವಂತಹ ಈ ರೀತಿಯಾದ ಕಾರ್ಯಕ್ರಮಗಳು ಸಹ ಸದಾಕಾಲ ಇದರಿಂದ ಆಗಬೇಕು ಎಂಬುದಾಗಿ ಈ ಸಂದರ್ಭದಲ್ಲಿ ಹೇಳುತ್ತಾ ನಿಮಗೆಲ್ಲರಿಗೂ ಸಹ ಮತ್ತೊಮ್ಮೆ ನಮ್ಮ ನಾರಾಯಣ ಸ್ಮರಣ ಪೂರ್ವಕವಾದ ಆಶೀರ್ವಾದಗಳನ್ನು ತಿಳಿಸ್ತಾ ಇದ್ದೇವೆ.
In the service of Their Holiness, Jagatguru Sri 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 Bharati Tirtha Mahaswamiji, Sri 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 Vidushekara Bharati Mahaswamiji, Polish T. Somasundaram Group of Companies, Guntur, represented by Polish T. Sri Hari Prasad Rao,
ಪೊಲಿಶೆಟ್ಟಿ ಶ್ಯಾಮ್ ಸುಂದರ್. We all